सहस्रदल परिणित महापद्मस्य पूर्वादीशानान्तदलेषु विमलाद्यष्टभिः परिवृतः कर्णिकोपरि सात्विकादित्रयान्विते तदुपरि अग्निमण्डलादिमण्डलत्रये ऋग्यजुस्सामाधर्वाङ्गिरसान्विते अनेककोटिसूर्यप्रकाश दिव्यसिंहासनस्योपरि प्रतिष्ठितस्य तेजो राशिभिः अखिल जगन्मातृश्रीभूनीलाभिः परिसेव्यमानस्य प्राच्यादेशान पर्यन्तं वासुदेवादिमूर्तिभिस्तेषां शक्तिभिः परिसेव्यमानस्य तद्बहिः आदिवराजाद्यष्टविष्टे विद्येश्वरैः परिसेव्यमानस्य तद्बहिः सुदर्शनादिदिव्यायुधधारभिः परिसेव्यमानस्य तद्बहिः अनन्तगरुडविश्वक्सेनादिनित्यैः परिसेव्यमानस्य द्वाराध्यक्षैः चण्डादिद्वारपालैः परिसेव्यमानस्य तद्बहिः इन्द्राद्यष्टलोकपालैः परिसेव्यमानस्य कुमुदाद्यष्टपार्षदेश्वरैः परिसेव्यमानस्य तद्बहिः परितः पञ्चकालपरायणैः भगवच्छेषकर्मनिष्ठैः सालोक्यादिपदस्थितैः नित्यतृप्तैः परिसेव्यमानस्य अखिल जगत्सृष्टिस्थितिसंहारकारणकर्तृभूतस्य वासुदेवस्य शङ्खचक्रगदाशार्ङ्गकृपाणपञ्चायुधधरस्य दिव्यरत्नखचितकेयूरहारनूपुरकौस्तुभमणिकुण्डलमण्डित श्रीदेवदेवस्य श्रीमन्नारायणदयावतीर्णकासारभूतमहदाक्वय भक्तिसार षडगोपकुलशेखर विष्णुचित्तभक्ताङ्घ्रिरेणु परकालादिदिव्यसूरिभिः आचार्य पंकजाक्षराममिश्रयामन गोष्ठे पूर्णवररङ्गकाञ्चे पूर्णादे ज्ञानसूरिभिः रामानुजादिस्वाचार्यवर्यैः भृगपुलस्य पुलः क्रतुमरि